गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मूकपञ्चशती आर्याशतकम्। कारणपरचिद्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणश्रीनिपाशं कठिनस्तनभरणम्रं कैवल्यानन्दकन्दम् अवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुधाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वम् पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमणया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यम् इन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चीमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्याम् आरूढयौवनाटोपाम् आगमवतंसकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरशृङ्गारितम् आश्रयामि काञ्चीगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम् काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनाम् कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे अधिकाञ्चीपरमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिमसर्वस्वसम्प्रदायेन अंकितशङ्करदेहाम् अंकुरितो रोजकङ्कणाश्लेषैः
अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चित् अद्भुतां बालाम् मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्चीमणो मे मनसिजसाम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीम् अम्बुमयीम् इन्दुमयीम् अम्बाम् अनुकम्पम् आदिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्मितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम् श्वेतामन्थरहसिते शातामध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीताकुचसीम्नि शाश्वती माता पुरदक्कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीम् पुण्या कापि पुरन्ध्री पुङ्कितकन्दर्पसम्पदा वपुषा पुलिनचरिकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमणिकम्पायाः तरुणिम सर्वस्वम् आद्यम् अद्राक्षम् पौष्टिककर्मविपाकं पौष्पशरं सविधसीम्निकम्पायाः अद्राक्षमातयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलेः संश्रितकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रत् उत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये